नमो नमः। शुभ संध्या। स्वागतं सर्वेषां। शांति न आगता। सरस्वती वंदनां वदामः। दिव्यांशी भवती वदतु। ओम सरस्वती नमस्तुभ्यं। समीर जी, श्रूयते मम ध्वनि? जी। दिव्यांशी भवती शृणोति? हरि ओम। दिव्यांशी, हरि ओम। अस्तु, भवान् मया सह वदतु समीर जी हैं। ओम ओम सरस्वती नमस्तुभ्यं। सरस्वती नमस्तुभ्यं। वरदे कामरूपिणी। वरदे कामरूपिणी। विद्यारंभं करिष्यामि। विद्यारंभं करिष्यामि। सिद्धिर्भवतु मे सदा। सिद्धिर्भवतु मे सदा। नमस्ते शारदे देवी। नमस्ते शारदे देवी। काश्मीरपुरवासिनी। काश्मीरपुरवासिनी। त्वामहं प्रार्थये नित्यम्। त्वामहं प्रार्थये नित्यं। त्वामहं प्रार्थये नित्यम्। त्वामहं प्रार्थये नित्यं। विद्यां बुद्धिं च देहि मे। विद्यां बुद्धि च देहि मे। विद्यां बुद्धिं च देहि मे। विद्यां बुद्धिं च देहि मे। पठामि संस्कृतं नित्यम्। पठामि संस्कृतं नित्यं। वदामि संस्कृतं सदा। वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक्। ध्यायामि संस्कृतं सम्यक्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो। संस्कृतस्य सदा भक्तो। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्। संस्कृते कृते जीवन्। संस्कृतस्य कृते जीवन्। संस्कृतस्य कृते जीवन्। संस्कृतस्य कृते यजन्। संस्कृतस्य कृते यजन्। आत्मानम् आहुतं मन्ये। आत्मानम् आहुतं मन्येत्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। रत्नाकराधौतपदाम्। रत्नाकराधौतपदाम्। हिमालयकिरीटिनीम्। हिमालयकीर्तिनीम्। ब्रह्मराजर्षिरत्नाढ्याम्। ब्रह्मराजश्रीरत्नाभ्याम्। ब्रह्मराजर्षिरत्नाढ्याम्। ब्रह्मराजऋषिरत्नाभ्याम्। वन्दे भारतमातरम्। वन्दे भारतमातरम्। नमो नमः। नमो नमः। दिव्यांशी श्रूयते? हरि ओम। दिव्यांशी, दिव्यांशी न शृणोति। एकक्षणम्।
person you are calling is currently busy. स्क्रीन शेयर भवति समीर जी? जी हो गया। अस्तु, अभवत्। दृश्यते? दृश्यते। ध्येयमन्त्रः अस्ति। ध्येयमन्त्रः। अस्तु। अस्तु। एतत् गीतम् अस्ति। गीतम्। दिव्यांशी शृणोति? हरि ओम। हाँ, समीर जी भवान गीतं गायतु हैं। अस्तु। संस्कृतेन पाठनम्। संस्कृतेन पाठनम्। संस्कृताय जीवनम्। संस्कृताय जीवनम्। संस्कृतेन पाठनम्। संस्कृतेन पाठनम्। संस्कृताय अर्पणम्। संस्कृताय अर्पणम्। एकैकपदमपि एकैकपदमपि निक्षिपाम तत्पथे। निक्षिपाम तत्पथे। प्रत्योहकण्टकम्। प्रत्यूहकण्टकम्। उत्खनाम तत्पथे। उत्खनाम तत्पथे। लक्ष्यमुन्नतं तदा। लक्ष्यमुन्नतं तदा। लक्ष्यम् उन्नतं। लक्ष्यमुन्नतं तदा। लक्ष्यम् उन्नतं तदा। प्राप्नुयाम तत्पथे। प्राप्नुयाम तत्पथे। संस्कृतेन पाठनम्। संस्कृतेन पाठनम्। संस्कृताय जीवनम्। संस्कृताय जीवनम्। संस्कृतेन पाठनम्। संस्कृतेन पाठनम्। संस्कृताय अर्पणम्। संस्कृताय अर्पणम्। चिन्तितं व्रतमिदम्। चिन्तितं व्रतमिदम्। न त्यजाम जीवने। न त्यजाम जीवने। स्वीकृतं व्रतमिदम्। स्वीकृतं व्रतमिदम्। न त्यजाम जीवने। न त्यजाम जीवने। परजनैरपि व्रतम्। परजनैरपि व्रतम्। कारयाम जीवने। कारयाम जीवने। संस्कृतेन पाठनम्। संस्कृतेन पाठनम्। संस्कृताय जीवनम्। संस्कृताय जीवनम्। संस्कृतेन पाठनम्। संस्कृताय अर्पणम्। संस्कृतेन पाठनम्। संस्कृताय अर्पणम्। संस्कृतेन चिन्तनम्। संस्कृतेन चिन्तनम्। मानसोल्लासनम्। मानसो उल्लासनम्। संस्कृतेन लेखनम्। संस्कृतेन लेखनम्। सर्वकार्यसाधनम्। सर्वकार्यसाधनम्। संस्कृतेन भाषणम्। संस्कृतेन भाषणम्। भरतवर्षभूषणम्। भरतवर्षभूषणम्। संस्कृतेन पाठनम्। संस्कृतेन पाठनम्। संस्कृताय जीवनम्। संस्कृताय जीवनम्। संस्कृतेन पाठनम्। संस्कृतेन पाठनम्। संस्कृताय अर्पणम्। संस्कृताय अर्पणम्। अस्तु, उत्तमम्। षष्ठी विभक्तिः। षष्ठी विभक्तिं वयं पूर्वं पठितवन्तः। किञ्चित् अभ्यासं कुर्मः। सीता रामस्य पत्नी।
वदतु पठतु भवान् षष्ठी विभक्तिं योजयतु तत्र। सीता रामस्य पत्नी। उत्तमम्। जवाहरलालः इन्द्राया जनकः। इंदिरायाः। इंदिराया जनकः। इंदिरायाः। जवाहरलालः इंदिराया जनकः। उत्तमम्। लक्ष्मणः लक्ष्मणः रामस्य अनुजः। पश्यतु अत्र क्रमः अस्ति, एकं द्वे अत्र अस्ति, त्रीणि अत्र अस्ति, चतुर्थ एवं। सीता रामस्य पत्नी। गणेशः शिवस्य पुत्रः। जवाहरलालः इंदिरया जनकः। इंदिराय। भवतां माइक् किञ्चित् दूरे स्थापयतु, बहु तत्र ध्वनि इको आगच्छति, किञ्चित् दूरे एवं। इदानीं वदतु। जवाहरलालः इंदिराया जनकः। उत्तमम्। कृष्णः रुक्मिण्याः रुक्मिण्याः। कृष्णः रुक्मिण्या पतिः। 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 हम्म, कृष्णः रुक्मिण्या पतिः। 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 लक्ष्मणः रामस्य अनुजः। उत्तमम्। रामः भरतस्य अग्रजः। शोभनम्। रामः अयोध्या अस्ति, अयोध्यायाः। रामः अयोध्यायाः नृपः। शोभनम्। सुमित्रा कौशल्याया भगिनी। कौशल्यायाः भगिनी। सुमित्रा कौशल्याया भगिनी। उत्तमम्। कंसः देवक्याः सहोदरः। कंसः देवक्या सहोदरः। देवक्याः सहोदरः। कंसः देवक्याः सहोदरः। सहोदरः। कंसः देवक्याः सहोदरः। उत्तमम्। एतत् गृहस्य द्वारम्। एतत् गृहस्य द्वारम्। एतत् गृहस्य द्वारम्। शोभनम्। इदानीं दिव्यांशी वदतु अग्रे। दिव्यांशी जी। किमर्थं न वदति? मौनं किमर्थम् आचरति? वदतु अग्रे। एकादश। सः नगरस्य मुख्यः। उत्तमम्। शिवः पार्वत्याः पतिः। पार्वत्याः। शिवः पार्वत्याः पतिः। शोभनम्। एतत् वृक्षस्य फलम्। उत्तमम्। लक्ष्मणः सुमित्रयाः पुत्रः। सुमित्रायाः। लक्ष्मणः सुमित्रायाः पुत्रः। उत्तमम्। विश्वामित्रस्य शिष्यः श्रीरामचन्द्रः। विश्वामित्रस्य शिष्यः श्रीरामचन्द्रः। वदतु, पुनः वदतु। विश्वामित्रस्य शिष्यः श्रीरामचन्द्रः। उत्तमम्। प्रद्युम्नस्य पितामही देवकी। उत्तमम्। दिल्ली भारतस्य राजधानी। राजधानी। दिल्ली भारतस्य राजधानी। उत्तमम्। एषा भगिन्या लेखनी। एषा भगिन्याः लेखनी। एषा भगिन्याः लेखनी। उत्तमम्।
मेघनादः रावणस्य पुत्रः। शोभनम्। अग्रे। अत्र विभक्ति। विश्वविद्यालयस्य प्रतिष्ठाता मालवीयवर्यः। विश्वविद्यालयस्य प्रतिष्ठाता मालवीयवर्यः। विश्वविद्यालयस्य प्रतिष्ठाता मालवीयवर्यः। विद्या न भवति, विद्या भवति। विद्या विद्या विद्यालयः महाविद्यालयः विश्वविद्यालयः। द्या विश्वविद्यालयः विश्वविद्यालयस्य। वदतु विश्वविद्यालयस्य। विश्वविद्यालयस्य प्रतिष्ठाता मालवीयवर्यः। वयं पठितवन्तः सः एषः। पठितवन्तः खलु? सः एषः। सः एषः। सा एषा। सा एषा। सः सुधाखण्डः एषः युवकः। सः सुधाखण्डः एषः युवकः। सा माला एषा महिला। सा माला एषा महिला। सा माला एषा महिला। सा माला एषा महिला। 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 अस्तु। बालकः। कः? बालकः। बालकः। बालकः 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 बालकाः। बालकः बालकाः। हाँ। समीर जी युवकः युवकाः। युवकः युवकाः। युवकाः। चषकः चषकाः। चषकः चषकाः। चषकाः। सुधाखण्डः सुधाखण्डाः। उत्तमम्। वाक्यद्वयं वदतु। चषकः चषकाः। शब्दद्वयम्। चषकः चषकाः। चमसः चमसाः। चमसः चमसाः। सुधाखण्डः सुधाखण्डाः। सुधाखण्डः सुधाखण्डाः। दण्डः दण्डाः। दण्डः दण्डाः। विद्युत्कोशः विद्युत्कोशाः। विद्युत्कोशः विद्युत्कोशाः। तालः तालाः। तालः तालाः। दर्पणः दर्पणाः। दर्पणः दर्पणाः। स्यूतः स्यूताः। स्यूतः स्यूताः। उत्तमम्। दिव्यांशी दीपः दीपाः। दीपः दीपाः। घटः घटाः। घटः घटाः। आसन्दः आसन्दाः। आसन्दः आसन्दाः। गोलदीपः गोलदीपाः। गोलदीपः गोलदीपाः। पिञ्जः पिञ्जः पिञ्जाः। अग्रे शिलाखण्डः शिलाखण्डः शिलाखण्डाः। करदीपः। करदीपः करदीपाः। उत्तमम्। एकवारं पुनः वदति समीर जी, स्वयं पठति।
चषकः तिष्ठतु चषकाः हरि ओम् तिष्ठतु इदानीं दिव्यांशी पठतु 10 पर्यन्तम् अग्रे पुनः समीरजी पठतु चषकः चषकाः चमसः चमसाः सुधाखण्डः सुधाखण्डाः दण्डः दण्डाः विद्युत्कोशः विद्युत्कोशाः तालः तालाः दर्पणः दर्पणाः स्यूतः स्यूताः पर्याप्तम् उत्तमम् हाँ समीरजी शुरुआत से प्रारंभ से दीपः दीपः दीपाः घटः घटाः आसन्दः आसन्दाः गोलदीपः गोलदीपाः पिञ्जः पिञ्जः शिलाखण्डः शिलाखण्डाः करदीपः करदीपाः उत्तमम् बालिका बालिका बालिकाः बालिका बालिकाः छात्रा छात्राः माला मालाः माला मालाः अस्तु दिव्यांशी माला मालाः माला मालाः अग्निपेटिका अग्निपेटिकाः अग्निपेटिका अग्निपेटिकाः अग्निशलाका अग्निशलाकाः अग्निशलाका अग्निशलाकाः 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 वर्तिका वर्तिकाः वर्तिका वर्तिकाः कुञ्चिका कुञ्चिकाः कुञ्चिका कुञ्चिकाः मापिका मापिकाः मापिका मापिकाः स्थालिका स्थालिकाः स्थालिका स्थालिकाः ई नास्ति अर्धसकारः अस्ति अर्धदन्त्यसकारः स्थालिका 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 स्थालिकाः पेटिका पेटिकाः पेटिका पेटिकाः उत्तमं शर्मा महोदय पत्रिका पत्रिकाः पत्रिका पत्रिकाः सञ्चिका सं- सञ्चिकाः सञ्जिका सञ्जिकाः प्रवेशिका प्रवेशिकाः प्रवेशिका प्रवेशिकाः छुरिका छुरिकाः छुरिका छुरिकाः पादरक्षा पादरक्षाः पादरक्षा पादरक्षाः इष्टिका इष्टिकाः इष्टिका इष्टिकाः नासिका नासिकाः नासिका नासिकाः अग्रे वदतु माला माला मालाः अग्निपेटिका अग्निपेटिकाः अग्निशलाका अग्निशलाकाः वर्तिका वर्तिकाः कुञ्चिका कुञ्चिकाः मापिका मापिकाः स्थालिका स्थालिकाः पेटिका पेटिकाः पत्रिका उत्तमम् अग्रे पत्रिका पत्रिकाः सञ्चिका सञ्चिकाः प्रवेशिका प्रवेशिकाः छुरिका छुरिकाः पादरक्षा पादरक्षाः इष्टिका इष्टिकाः नासिका नासिकाः शोभनम् घटी ई इकारान्त अत्र आकारान्त स्त्रीलिङ्ग शब्दः पश्यन्तु अत्र अकारान्त पुल्लिङ्ग शब्दः
चषकः चषकाः पुल्लिङ्गे एकवचने चषकः बहुवचने चषकाः एकवचनं बहुवचनम् अस्तु अत्रापि बालिका बालिकाः छात्रा छात्राः माला मालाः एकवचनं बहुवचनम् इदानीम् ईकारान्त स्त्रीलिङ्गशब्दः घटी ई घटी घट्यः घटी घट्यः दूरवाणी दूरवाण्यः दूरवाणी दूरवाणी दूरवाण्यः घटी घट्याः घट्यः घट्याः घटी घट्यः दूरवाणी दूरवाण्यः लेखनी लेखन्यः लेखनी लेखन्याः अंकनी अंकन्यः अंकनी अङ्कन्यः मार्जनी मार्जन्यः मार्जनी मार्जन्यः मार्जनी मार्जन्यः मार्जनी मार्जन्यः वर्णलेखनी वर्णलेखन्यः वर्णलेखनी वर्णलेखन्यः घटी घट्यः घटी घट्यः सूची सूच्यः सूची सूच्यः कूपी कूप्यः कूपी कूप्यः योजनी योजन्यः योजनी योजन्यः सम्मार्जनी सम्मार्जन्यः सम्मार्जनी सम्मार्जन्यः भगिनी भगिन्यः भगिनी भगिन्यः उत्तमम् हाँ महोदय समीर जी वदतु सम्मार्जनी सम्मार्जनी सम्मार सम्मार्जन्यः भगिनी भगिन्यः भगिन्यः जननी जनन्यः जननी जनन्यः अंगुली अंगुल्यः अंगुली अंगुल्यः द्रोणी द्रोण्यः द्रोणी द्रोण्यः देवी देव्यः देवी देवयः देव्यः देव्यः दूरवाणी दूरवाण्यः दूरवाणी दूरवाण्यः उत्तमम् 1 तः 10 पर्यन्तं वदतु लेखनी लेखन्यः अंकनी अंकनयः मार्जनी अंकन्यः अंकनी अंकन्यः मार्जनी मार्जन्यः वर्णलेखनी वर्णलेखन वर्णलेखनी वर्णलेखनी वर्णलेखन्यः वर्ण वर्ण वर्णलेखनी वर्णलेखन्यः वर्णलेखनी वर्णलेखन्यः घटी घट्यः सूची सूच्यः सूची कूपी सूची नहीं सू ऊ दीर्घ उकारा सूची सूची सूच्यः कूपी कूप्यः योजनी योजनयः योजन्यः योजनी योजन्यः योजनी योजन्यः सम्मार्जनी सम्मार्जन्यः सम्मार्जनी सम्मार्जन्यः भगिनी दिव्यांशी वदतु अग्रे सम्मार्जनी सम्मार्जनी सम्मार्जन्यः भगिनी भगिन्यः जननी जनन्यः अंगुली अंगुल्यः द्रोणी द्रोण्यः देवी देव्यः दूरवाणी दूरवाण्यः उत्तमम् इदानीं नपुंसकलिङ्गं फलं फलानि फलं फलानि लोकयानं लोकयानानि बसयानं बसयानानि लोकयानं लोकयानानि चित्रं चित्राणि समीर जी चित्रं चित्राणि चित्रं चित्राणि फलं फलानि फलानि द्वयमपि वदतु एकवचनं बहुवचनं फलं फलानि
फलं फलानि पत्रं पत्राणि पत्रं पत्राणि विमानं विमानानि विमानं विमानानि विमानं विमानानि विमानं विमानानि विमानानि विमानं विमानानि विमानं विमानानि विमानानि विमानं विमानानि विमानं विमानानि उत्तमं तिलकं तिलकानि तिलकं तिलकानि तिलकं नहीं तिलकं तिलकं तिलकानि तिलकं तिलकानि पुष्पं पुष्पाणि पुष्पं पुष्पाणि उत्तमं कन्दुकं कन्दुकानि कन्दुकं कन्दुकानि शोभनं हा दिव्यांशी पुस्तकं पुस्तकानि पुस्तकं पुस्तकानि उपनेत्रम् उपनेत्राणि उपनेत्रम् उपनेत्राणि नेत्रं नेत्राणि उपनेत्रम् उपनेत्राणि उपनेत्रम् एतदस्ति नेत्रम् एतदस्ति नेत्रं नेत्राणि नेत्रं नेत्राणि उपनेत्रम् उपनेत्राणि उपनेत्रम् उपनेत्राणि फेनकं फेनकानि फेनकं फेनकानि लोकयानं लोकयानानि लोकयानं लोकयानानि करवस्त्रं करवस्त्राणि करवस्त्रं करवस्त्राणि व्यजनं व्यजनानि व्यजनं व्यजनानि द्वारं द्वाराणि द्वारं द्वाराणि मुखं मुखानि मुखं मुखानि उत्तमम् अग्रे वदतु प्रथमतः सप्तपर्यन्तम् चित्रं चित्राणि उत्तमम् फलं फलानि पत्रं पत्राणि विमानं विमानानि तिलकं तिलकानि पुष्पं पुष्पाणि कन्दुकं कन्दुकानि पुस्तकं पुस्तकानि पर्याप्तम् उत्तमं समीर जी उपनेत्रम् उपनेत्राणि फेनकं फेनकानि लोकयानं लोकयानानि करवस्त्रं करवस्त्राणि व्यजनं व्यजनानि व्यजनं द्वारं व्यजनं व्यजनं व्यजनानि द्वारं द्वाराणि मुखं मुखानि वदतु व्यजनं व्यजनं व्यजनानि अग्रे द्वारं द्वाराणि मुखं मुखानि उत्तमम् बालकः बालकाः बालकः बालकाः बालकः एकवचनम् अकारान्त पुल्लिंग शब्दः बालकः बहुवचने बालकाः महिला आकारान्त स्त्रीलिंग शब्द महिला महिलाः नदी ईकारान्त स्त्रीलिंग शब्दः नद्यः नदी नद्यः फलम् अकारान्त नपुंसकलिंग शब्दः फलं फलानि पठति वा बालकः बालकाः महिला महिलाः नदी नद्यः फलं फलानि कः पठति पठतु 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 बालकः बालकाः महिला महिलाः नदी नद्याः फलं फलानि नदी नद्यः नद्याः नहीं नद्यः अह
नदी नद्याः नद्यः। दिव्यांशी। बालकः बालकाः महिला महिलाः नदी नद्यः फलं फलानि। उत्तमम्। इदानीं मिश्रिताभ्यासं कुर्मः। अस्तु, मिश्रिताभ्यासम्। अत्र अस्मिन् अभ्यासे अकारान्त पुल्लिंग शब्दाः, आकारान्त स्त्रीलिंग शब्दाः, ईकारान्त स्त्रीलिंग शब्दाः, अकारान्त नपुंसकलिंग शब्दाः सन्ति। मिश्रित रूपेण सर्वे शब्दाः सन्ति। एकवचने शब्दाः सन्ति। वयम् एकवचनात् बहुवचने परिवर्तनं कुर्मः। अस्तु, वयं जानीमः पुल्लिंग शब्दस्य कथं परिवर्तनं भवति बहुवचने, बहुवचन रूपं किं भवति, एकवचन रूपं किं भवति, वयम् इदानीं पर्यन्तम् अभ्यासं कृतवन्तः एव। अतः इदानीं परीक्षणम् अस्ति भवतः। कथम् अस्माकम् अभ्यासः अभवत्, वयं जानीमः वा न जानीमः वा, तस्य अधुना वयं स्वयमेव स्वस्य परीक्षणं कुर्मः। समीर जी, आरम्भं करोतु। पर्णं पर्णानि लोकयानं लोकयानानि विमानं विमानानि विमानानि विमानं विमानानि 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 विमानं विमानानि मार्जनी मार्जनानि मार्जन्यः मार्जन्यः दर्वी दर्व्याः दर्व्यः दर्व्यः ध्वनिमुद्रिका ध्वनिमुद्रिकाः माला मालाः चषकः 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 नहीं चषकः चषकः चषकाः चिटिका चिटिकाः इष्टिका इष्टिकयाः इष्टिकया इष्टिकाः इष्टिकाः। अत्र चीटिका भवति। अत्र किञ्चित् टङ्कणदोषः। चकारे दीर्घ इकारः अस्ति। चीटिका चीटिकाः। अस्तु इष्टिका इष्टिकाः दर्पणः दर्पणाः मापपट्टः मापपट्टाः तालः तालाः औषधम् औषधानि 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 उत्तमम्। गन्ध अग्रे दिव्यांशी। गन्धवत्रिका पुनः वदतु। गन्धवर्तिका गन्धवर्तिकाः योजनी योजन्याः योजन्यः योजन्याः कूपी कूप्या कूप्याः कूप्याः फलं फलानि हस्त हस्तः हस्तः हस्ताः पादुका पादुकाः पत्रं पत्राणि चित्रं चित्राणि आसनं आसनानि वस्त्रं वस्त्राणि वातायनं वातायनानि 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 मार्गः मार्गाः व्यञ्जनं व्यञ्जनानि व्यञ्जनं नास्ति व्यजनम् अस्ति। व्यजनं व्यजनानि आसन्दः आसन्दाः आपणः आपणाः यानं यानानि। प्रथमतः 14 पर्यन्तं वदतु। पर्णं
पर्णानि लोकयानं लोकयानानि विमानं विमानानि मार्जनी मार्जन्यः दर्वी दर्व्यः ध्वनिमुद्रिका ध्वनिमुद्रिकाः माला मालाः चषकः चषकाः चिटिका चीटिका चिटिकाः चीटिका चीटिका चीटिकाः इष्टिका इष्टिकाः दर्पणः दर्पणाः मापपट्टः मापपट्टाः तालः तालाः औषधम् औषधानि उत्तमं समीर जी गंधवर्तिका गन्धवर्तिकाः योजनी योजन्यः कूपी कूपयः ओप्यः फलं कूप्यः फलं फलानि हस्तः हस्तानि पादुका पादुकानि पादुका पत्रम् अच्छा पादुका पादुकाः पत्रं पत्राणि चित्रं चित्राणि आसनम् आसनानि वस्त्रं वस्त्राणि वातायनं वातायनानि वातायनं वातायनं वातायनानि मार्गः वातायनानि वातायनं वातायनानि वातायनं वातायनानि वातायनं वातायनानि मार्गः मार्गाः व्यजनं व्यजनानि व्यजनं आसन व्यजनं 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 व्यजनानि आसन्दः आसन्दाः आपणः आपणाः यानं यानानि उत्तमम् छात्रः छात्राः इदानीं किमस्ति बहुवचनमपि अस्ति यत्र बहुवचनम् अस्ति तत्र एकवचनं वयं वदामः यत्र एकवचनम् अस्ति तत्र बहुवचनं वदामः इदानीमपि मिश्रिताभ्यासः अस्ति अस्तु मिश्रितः अभ्यासः मिश्रिताभ्यासः इदानीं दिव्यांशी प्रारम्भं करोति छात्रः छात्र छात्राः छात्रः छात्राः नद्यः नद्याः नदी भवति एकवचने अत्र बहुवचने लिखितमस्ति भवती एकवचने वदतु नदी नद्यः नद्यः नदी न एकवचनं पूर्वं वदतु अनन्तरं बहुवचने वदतु नदी नद्यः नेत्रं नेत्राणि बालिका बालिकाः भवत्याः भोजनपात्राणां ध्वनिः आगच्छति अत्र भवती कार्यमपि करोति मन्ये नहीं का करोति कार्यं नगरी नगर्याः नगर्यः नगर्याः यन्त्रं यन्त्राणि विश्वविद्यालयः विश्वविद्यालयाः विश्वविद्यालयः विद्या विश्वविद्यालयाः फलं फलानि फलकं फलकानि कर्णः कर्णाः नासिका नासिकाः हस्तः हस्ताः मार्गः मार्गाः पुस्तकं पुस्तकानि कान्ता कान्ताः उत्तमं समीर महोदय
पत्न्याः पत्नी हम्म। गजः गजः मापिका गजः गजः गजः। हम्म। मापिका मापिका मापिकः कुञ्चिकाः कुञ्चिका आसन्दः आसन्दाः सूच्याः सूच्याः ऊची। सूची सूच्याः सूची दर्पणाः दर्पणः पादः पादाः छत्राणि छत्राणि छत्रयः छत्रम फलं फलानि छत् छत्रम छत्राणि। अस्तु अस्तु क्षमा छत्राणि छत्रं पिञ्जाः पिञ्जः दण्डाः दण्डः अङ्गुल्याः अङ्गुल्याः अंगुली सेवकः अंगुली अंगुल्यः। लेखनी लेखन्यः। ई नगरी नगर्यः। अंगुली अंगुल्यः। अङ्गुल्यः अङ्गुली सेवकः सेवकाः द्वाराणि द्वारं भाषाः भाषः भाषा बालिका भाषाः बालिकाः। भाषा भाषाः। भाषाः भाषा संस्कृतम एका भाषा एकवचनम भाषा। संस्कृत भाषा। संस्कृतम हिंदी आंग्लम तेलुगु तमिल मलयालम कन्नड़ा। पुनः पंजाबी मराठी गुजराती एवं भिन्न भिन्न भाषाः सन्ति। बंगभाषा असमीया हैं। तो एवं सर्वभाषा यदा भवति तदा बहुवचने भाषाः। अस्तु इदानीं वदतु। बालकः बालकाः वानरः वानराः छात्रः छात्राः माला मालाः घटी घट्यः आम्रम् आम्राणि लोकयानं लोकयानानि लोकयानानि। लोकयानं लोकयानानि उत्तमम्। हाँ, एषः बालकः। एते बालकाः। एषः बालकः। एते बालकाः। एषः एते। एषः बालकः। एते बालकाः। एषः वानरः। एते वानराः। एषः एते। तथैव सः बालकः। ते बालकाः। सः ते। एषः एते। सः वानरः। ते वानराः। अस्तु। सः कः? समीर जी, सः कः? सः बालकः सः बालकः। सः बालकः सः कः? सः बालकः ते बालकः। ते के? एषः बालकः ते के? ते एते बालकाः उत्तमम्। कः वानरः? दिव्यांशी। एषः वानरः। कः वानरः? समीर जी, कः वानरः? एषः वानरः के वानराः? एते वानराः उत्तमम्। सः ते। एषः एते। कः के? कः के? सम्यक्। सम्यक् अग्रे बालिका। सा बालिका।
ताः बालिकाः। का बालिका? सा बालिका। काः बालिकाः? ताः बालिकाः। बालिका बालिकाः। सा बालिका ताः बालिकाः। का बालिका? एषा बालिका। काः बालिकाः? एताः बालिकाः। छात्रा। का छात्रा? एषा छात्रा। काः छात्राः? एताः छात्राः। अस्तु। माला। का माला? समीर जी, का माला? सा माला। काः मालाः? ताः मालाः। उत्तमम्। एषा। का घटी? एषा घटी। काः घट्यः? एताः घट्यः। का घटी? एषा घटी। काः घट्यः? एतः घट्यः। एताः घट्यः। एताः घट्यः। उत्तमम्। फलम्। एतत् फलम्। एतत् आम्रम्। एतत् आम्रफलम्। किमपि वदामः। एतत् आम्रम्। एतानि आम्राणि। किम् आम्रम्? एतत् आम्रम्। कानि आम्राणि? एतानि आम्राणि। एतत् एतानि। तत् तत् लोकयानम्। किं लोकयानम्? तत् लोकयानम्। तानि लोकयानानि। कानि लोकयानानि? तानि लोकयानानि। हाँ समीर जी, किं फलम्? एतत् कानि फलम्। फलानि? एतानि फलानि। किं लोकयानम्? तत् कानि लोकयानम्। लोकयानानि? तानि लोकयानानि। उत्तमम्। दिव्यांशी, कः बालकः? एषः बालकः। के बालकाः? ते बालकाः। एते बालकाः। एषः एते। कः बालकः? एषः एषः बालकः। कः बालकः? एते बालकाः। कः बालकः? एषः बालकः। कः बालकः? एषः बालकः। के बालकाः? एते बालकाः। उत्तमं। सः वानरः। ते वानराः। कः वानरः? सः वानरः। के वानराः? ते वानराः। उत्तमं। सा छात्रा। ताः छात्राः। का छात्रा? सा छात्रा। काः छात्राः? ता छात्राः। उत्तमं। माला। एषा माला। एताः मालाः। का माला? एषा माला। काः मालाः? ए- एताः मालाः। एताः माला। का माला? एताः मालाः। हम्म। सा घटी। का घटी? सा घटी। घटी। ताः घट्यः। काः घट्यः? ताः घट्यः। का घटी? सा घटी। काः घट्यः? ता घट्यः। एषा घटी। एताः घट्यः। का घटी? एषा घटी। एतः घट्यः। एताः। एताः घट्यः। किं फलम्? तत् फलम्। तत् फलम्। तानि फलानि। कानि फलानि? तानि फलानि। किं फलम्?
एतत् फलम् कानि फलानि तानि फलानि एतानि फलानि एतत् एतानि तत् तानि एतत् एतानि किं लोकयानं तत् तत् लोक तानि लोकयानानि कानि लोकयानानि तानि लोकयानानि एतत् लोकयानं किं लोकयानं एतत् लोकयानं कानि लोकयानानि एतानि एतानि लोकयानानि उत्तमं सः ते एषः एते पुल्लिङ्गे सा ताः एषा एताः तत् तानि एतत् एतानि हाँ कः के का काः किं कानि समीर महोदय पठतु वचन परिवर्तनं करोतु स ते क्षमा कीजिएगा, थोड़ा नेटवर्क समस्या, इसलिए अभी हम पढ़ नहीं सकते। न भवान् वदतु श्रूयते अस्तु अस्तु। अब ठीक है। सः ते एषः एते सा ताः एषा एताः तत् तानि एतत् एतानि। उत्तमं दिव्यांशी पठतु सः ते एषः एते सा ताः एषा एताः तत् तानि एतत् एतानि। उत्तमम् इदानीं वाक्यानि वदतु पठतु महोदय दिव्यांशी पठतु सः बालकः ते बालकाः उत्तमम् एषः युवकः एते युवकाः सा महिला ताः महिलाः एषा बालिका एताः बालिकाः तत् पुष्पं तानि पुष्पाणि एतत् पुस्तकम् एतानि पुस्तकानि भवान् सज्जनः भवन्तः सज्जनाः भवती लेखिका भवत्यः भवती लेखिका भवत्यः लेखिकाः अहं भारतीयः अहं भारतीयः वयं भारतीयाः। उत्तमं समीर महोदय सः बालकः ते बालकाः एषः युवकः एषः युवकः एते युवकाः सा महिला ताः महिलाः एषा बालिका एताः बालिकाः तत् पुष्पं तानि तत् पुष्पं तानि पुष्पाणि एतत् पुस्तकम् एतानि पुस्तकानि भवान् सज्जनः भवान् सज्जनः सज्जनः द्वित्वम् अस्ति जकारद्वयं सज्जनः भवान् सज्जनः भवन्तः सज्जनाः भवती लेखिका भवत्याः लेखिकाः अहं भारतीयः वयं भारतीयाः भारतीयाः अहं भारतीयः वयं भारतीयाः। उत्तमम् अग्रे दिव्यांशी सः बालकः सः सज्जनः सा जननी वचन परिवर्तनाभ्यासः करणीयः अस्ति सः बालकः ते बालकाः सः बालकः ते बालकाः सः सज्जनः ते सज्जनाः सा जननी
ताः एषा जनन्यः, ताः जनन्यः। ता जनन्यः, सा भगिनीः, भगिनी ता विसर्ग कुत्र अस्ति? सा सा भगिनी। भगिनी, ता भगिन्याः, ताः विसर्गः अस्ति, ताः भगिनी। ताः भगिन्याः, भगिन्यः। भगिन्यः, हम्म। एषा कन्या, एताः कन्याः। एताः कन्याः, हम्म। सः पुरुषः, हम्म। ते पुरुषाः, हम्म। एषः दुष्टः, ए- एते दुष्टाः। एते दुष्टाः, हम्म। तत् पुष्पम्, तानि पुष्पाणि। एतानि पुष्पाणि, उत्तमं। जी समीर महोदय। एतत् वनम्, एतानि वनानि, उत्तमम्। एषा नासिका, एतः एताः, एताः। नासिकाः, एषा नासिका, एताः नासिकाः, शोधन। एतत् मुखम्, एतानि मुखानि, तत् फलं, तानि फलानि, एतत् सङ्गणकम्, एतानि सङ्गणकानि, एषा कूपी, एतः कूप्यः, सा घटी, ताः। ताः घट्याः, एषः दर्पणः, एते दर्पणाः, एतत् पर्णम्, एतानि पर्णानि, सः आसन्दः, सः एते ते। सः ते। ते आसन्दाः, तत् पुस्तकम्, तानि पुस्तकं पुस्तका नहीं, पुस्तकं। तत् पुस्तकम्, तत् तानि पुस्तकानि, एषः वृक्षः, ते वृक्षाः, एषः वृक्षः, एते वृक्षाः। एषः वृक्षः, एते वृक्षाः। दिव्यांशी। दिव्यांशी अस्ति। जी, सः बालकः, हम्म। बहुवचने ते ते बा-। बाल ते बालकाः, हम्म। ते नागरिकाः, सः नागरिकः, नाग नहीं, नागरिकः। सः नागरिकः, ते नागरिकाः। सः नागरिकः, ते नागरिकाः, उत्तमम्। सा भगिनी, एषा। एषा भगिनी, एताः ए- भगिन्यः। एताः भगिन्यः, भगिन्यः। भगिन्यः, हम्म। सा नासिकाः, ताः ता नासिकाः, नासिका। ताः नासिका। सा नासिका, ताः नासिकाः, हम्म। तत् चित्रम्। तत् चित्रम्, तानि चित्राणि। तानि चित्राणि, हम्म। ए- एतानि, एतत् एतानि, एतत् छत्रम्, एतानि छत्राणि। एतत् छत्रम्, एतानि छत्राणि, हम्म। एषः महोदयः, एते महोदयाः। एषः महोदयः, एते महोदयाः, हम्म। सा बालिका, ए- ए- एत
वदतु। ताः बालिकाः तत्तानि द्वारं द्वाराणि। तत् द्वारं तानि द्वाराणि। हम्म, एताः भगिन्यः एषा भगिनी एताः भगिन्यः। एषा भगिनी एताः भगिन्यः। स पिञ्ज ते पिञ्जः पिञ्जा। हम्म, ए- एषा चीटिका। एषा चीटिका एताः चीटिकाः। हम्म, सा गायिका ता गायिकाः। हम्म, एषः अग्रज एते। एते अग्रजाः। सः। सः स्यूतः ते स्यूताः। उत्तम। शर्मा जी, शर्मा महोदय। सा सूचिका सा संचिका। सा सञ्चिका ताः सञ्चिकाः सा देवी ताः देव्यः। ताः देव्याः तानि वस्त्राणि तत्वस्त्राणि तत्वस्त्राणि तत् वस्त्र तत्वस्त्रं तानि वस्त्राणि। तत् वस्त्रं तानि वस्त्राणि। एषा द्रोणी एताः द्रोण्याः। भवान् लेखकः भवतः बहु खट्पट ध्वनिः आगच्छति। भवान् लेखकः भवन्तः लेखकाः। भवन्तः लेखकाः अहं छात्रः वयं छात्राः भवत्याः सेविकाः। अरे भवता भवता बहु ध्वनि किमर्थम् आगच्छति? हाँ मध्ये मध्ये खट् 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 ध्वनि आगच्छति। अस्तु अस्तु भवती सेविका भवत्यः सेविकाः। भवती सेविकाः भवत्याः सेविकाः वयं भवती सेविका भवत्यः सेविकाः। भवती सेविका भवत्याः सेविकाः वयं भारतीयः अहं भारतीयः भवन्तः भवान् धीवराः भवान् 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 धीवरा भवन्तः धीवराः एषः धीवरः एते धीवराः तानि नगराणि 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 तानि नगराणि तत् नगरम् तत् नगरं भवती आत्मीया भवान् आत्मीय भवती भवत्याः आत्मीया भवत्यः आत्मीयाः। भवती आत्मीया भवत्याः आत्मीय भवत्याः भवती आत्मीया भवत्यः आत्मीयाः। भवती आत्मीया भवत्याः आत्मीयाः भवत्याः प्रतिवेशिन्यः भवती प्रतिवेशिन्याः भवती प्रतिवेशिनी भवती प्रतिवेशिनी एषा देवेभ्यः प्रतिवेशिनी प्रतिवेशिन्यः लेखनी लेखन्यः। अस्तु हम्म, एषा दूरवाणी एताः दूरवाण्यः ताः जनन्यः सा जनन्यः जननी। सा जननी। अस्तु तर्हि पर्याप्तमस्ति आज के लिए। अद्य एतावदेव भवतु। अभ्यासं कृत्वा आगच्छन्तु महोदयाः।
अभ्यासः आवश्यकः। संस्कृतं पठनेन संपूर्ण मस्तिष्कस्य विकासः भवति इति अस्माकं पूर्वजाः ऋषयः मुनयः महर्षयः तपस्विनः मनीषिणः विद्वांसः आचार्याः उक्तवन्तः सन्ति। तेषाम् अनुसन्धानं जीवनस्य अनुभवः। इदानीन्तन ये वैज्ञानिकाः सन्ति ते अपि प्रमाणयन्ति यत् संस्कृत अध्ययनेन सम्पूर्णस्य अपि मस्तिष्कस्य विकासः शीघ्रं भवति। यदि कोऽपि जनः कश्चित् जनः केवलम् आङ्ग्लभाषां पठति, केवलम् इंग्लिश लैंग्वेज पठति, तदा तस्य केवलं मस्तिष्कस्य अर्धभागस्य विकासः भवति। हाफ ब्रेन, केवलं वन साइड, अर्धभाग। यदि भारतीय भाषाः पठति, भारतीय भाषा यथा हिंदी, पंजाबी, बंगला, अवधी, ब्रज भाषा व अन्य भारतीय भाषा कन्नड़ा, तमिल, तेलुगु इत्यादि, तो भारतीय भाषाणां पठनेन तस्य द्वयोः भागयोः विकासः भवति। वाम मस्तिष्कस्य दक्षिण मस्तिष्कस्य च। मस्तिष्कस्य भागद्वयम्, वामभागः दक्षिणभागः। वामभागस्य केवलम् आङ्ग्लपठनेन दक्षिणभागस्य वामभागस्य द्वयोः भागयोः विकासः भारतीयभाषाणां पठनेन भवति। परन्तु यदि संस्कृतं पठति तदा सम्पूर्णस्य अपि मस्तिष्कस्य विकासः। अत्र अग्रे पृष्ठे वाम दक्षिणं सर्वं सम्पूर्ण ब्रेन, सम्पूर्णं मस्तिष्कं सुविकसितं भवति। अतः संस्कृतं वैज्ञानिकी भाषा, साइंटिफिक लैंग्वेज अस्ति। अस्याः भाषायाः विज्ञानम् अत्यन्तं सुव्यवस्थितम् अस्ति। अस्याः भाषायाः व्याकरणम् अत्यन्तं सुव्यवस्थितम् अस्ति। अतः एषा वैज्ञानिकी भाषा। अस्तु, कारणं संस्कृत भाषा यथा लिख्यते तथैव पठ्यते, यथा संस्कृत भाषायाः लेखनं भवति तथैव उच्चारणम् अपि भवति। अतः अस्याः संस्कृत भाषायाः, वैज्ञानिक भाषायाः, वेद भाषायाः, देव भाषायाः, अमृत भाषायाः उच्चारणम् अपि अत्यन्तं शुद्धं भवति, सुव्यवस्थितं भवति, सुपरिष्कृतं भवति, वैज्ञानिकं भवति। अतः उच्चारण दृष्ट्या अपि एषा भाषा अत्यन्तं वैज्ञानिकी अस्ति। अतः अस्याः भाषायाः सम्पूर्णं व्याकरणं सुव्यवस्थितं। कः कृतवान्? महर्षि पाणिनिः। महर्षि पाणिनिः संस्कृत भाषायाः व्याकरणं न लिखितवान् केवलं, सर्व भारतीय भाषाणां व्याकरणं। संस्कृतस्य व्याकरणं केवलं संस्कृतस्य व्याकरणं नास्ति। पाणिनीयं यद् व्याकरणम् अस्ति, महर्षि पाणिनिः यद् व्याकरणं रचितवान् तत् केवलं संस्कृत भाषायाः व्याकरणं न, अपितु संपूर्ण भारतीय भाषाणां व्याकरणं, सर्वभाषाणां व्याकरणम्। कथं वर्णः भवति, कथम् अक्षरं भवति, कथं शब्दः, कथं वाक्यं, कथं भाषा, अत्र अत्यन्तं गभीरं विज्ञानं भवति। तस्य विज्ञानस्य नाम भवति भाषा विज्ञानम् इति। भाषाया अपि विज्ञानं। वयं चिन्तयामः साइंस इत्युक्ते केवलं वयम् अन्तरिक्षे मिसैल् लांच कुर्मः तदेव विज्ञानं भवति, तथा नास्ति।
विज्ञानम् अर्थात विशिष्टं ज्ञानं, भाषाया अपि विशिष्टं ज्ञानं भवति। सम्पूर्णं ज्ञानं भाषायाम् एव निबद्धम् अस्ति। ग्रन्थाः सन्ति, ग्रन्थेषु ज्ञानं विज्ञानं सर्वम् अस्ति, परन्तु तत्र लिपिः अस्ति, भाषा अस्ति, भाषायां ज्ञानम् अस्ति। अतः भाषा अपि अत्यन्तं महत्त्वभूतं विज्ञानं भवति। अस्तु, तथैव पदार्थविज्ञानम्, अन्तरिक्षविज्ञानं, भूगर्भविज्ञानं, पर्यावरणविज्ञानं, सम्यक् भौतिकविज्ञानं, रसायनविज्ञानं, गणितविज्ञानं, ज्योतिषविज्ञानम्, एवं सर्वं ज्ञानं विज्ञानम् एव अस्ति, सर्वं वेदेषु अस्ति। अतः यदि वयं संस्कृतभाषां समीचीनरीत्या पठामः तदा अस्माकं ज्ञानं भवति, अस्माकं वेदेषु अस्माकं शास्त्रेषु कीदृशम् अद्भुतं ज्ञानं विज्ञानम् अस्ति। तदर्थं सर्वप्रथमं भाषायाः ज्ञानम् आवश्यकम्। अतः वयं भाषायाः अभ्यासं कुर्मः। अस्तु, तर्हि समापयामः, शान्तिमन्त्रेण समापयामः। दिव्यांशी शान्तिमन्त्रं वदतु। ॐ सर्वे भवन्तु सुखिनः। ॐ सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु। सर्वे भद्राणि पश्यन्तु। मा कश्चित् दुःखभाग् भवेत्। मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। अस्तु, सर्वेभ्यः धन्यवादः। नमो नमः। पुनर्मिलामः। राम राम पुनर्मिलामः।